श्रीमात्रे नमः चतुर्भिः श्रीकण्ठै शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिस्सिम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्रुत्रिवलया त्रिरेखाभिस्सार्धम् तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् तपोभिर्दुष्प्रापामपि गिरिससायुज्यपदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवा पाङ्गालोके पतितमनुधावन्ति सतसः गलद्विणीबन्धाः कुचकलशविस्रस्तसिचया हठात् त्रुट्यत्काञ्च्यो विगळितदुकूलायुवतयः क्षितौषट्पञ्चाशद्विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले द्विवि द्विषट्त्रिंशन्मनसि चतुष्षष्टिरिति ये मयुगास्तेषा मप्युपरि तव पादाम्बुजयुगम् सरजोत्स्नाशुद्धाम् घुटिका पुस्तक पुस्तककरां सकृन्त्वा नत्वा कथमिवसतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरी नापणितयः वीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चिप्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सावित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुचायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वी मरुनिमणिमग्नां स्मरति यः भवन्त्यस्य त्रस्य ध्वनहरिणशालीनयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुजयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्य नयति वनिता इत्यति लघु त्रिलोकीमप्या सुभ्रमयति रवीं दुस्तनयुगां गिरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वा माधत्ते ससर्पाणां दर्पं शमयति शकुन्ताधिप से इ ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया